इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य महाराष्ट्रस्य नासिक नगरे 27तमः राष्ट्रिय युव महोत्सवः शुभारम्भितः। प्रोक्तवान् च यत् भारतस्य युवशक्तिः देशस्य विकासम् अग्रे नीयति। रक्षानुसन्धान विकास संघटनेन अद्य ओडिशायाः चान्दीपुर तटे आकाशीय प्रक्षेपास्त्रस्य साफल्येन परीक्षणं कृतम्। संयुक्तराष्ट्र परिषदा मुम्बई आतंकी आक्रमणस्य प्रमुखस्य षड्यन्त्रकर्तुः आतंकी संघटनस्य लश्करे तैयबा इत्येतस्य समूहस्य सदस्यस्य हाफिज अब्दुल सलामी भुट्टागी इत्यस्य मृत्युः पुष्टीकृतः। अशेषे उत्तरभारते भीषण शीतलहर्याः प्रकोपो वर्तते। अपि च इण्डोनेशियायां जकार्तायां एशियाई ओलम्पिक लक्ष्यसाधक प्रतिस्पर्धायां पुरुषाणां 50 मीटर राइफल 3 पोजिशन इति स्पर्धायां अखिल श्योराण स्वर्ण पदकं विजितवान्। ऐश्वर्य प्रताप सिंहः तोमरेण रजत पदकं विजितवान्। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य महाराष्ट्रस्य नासिक नगरे 27तमः राष्ट्रिय युव महोत्सवः शुभारम्भितः। अवसरेऽस्मिन् तेन भणितं यत् भारतदेशः अद्य विश्वस्य 5 शीर्ष अर्थव्यवस्थासु अन्यतमो वर्तते। यूनाम् आदर्शः स्वामी विवेकानन्दस्य जयन्त्यवसरे महोत्सवस्यास्य आयोजनं भवति। 5 दिवसात्मकस्यास्य मुख्योद्देश्यं वर्तते मेरा भारत विकसित भारत @47उत्तर 2020 यूनैः द्वारा यूनान् कृते इति। प्रधानमन्त्रिणा युवजन महोत्सवः शुभाशंसितः। अवसरेऽस्मिन् विभिन्न राज्यैः स्वीय स्थानीय सांस्कृतिक रिक्तविषये कार्यक्रमाः प्रस्तुताः। सुख्यात कालाराम मन्दिरे दर्शनं विधाय गोदावरी नद्याः महाआरती अपि विहिता प्रधानमन्त्रिणा। अत्र नासिक स्थलस्य परम्परा प्राविध्याः अद्भुत संयोजनं दरीदृष्टम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रधानमन्त्री च नरेन्द्र मोदी स्वामी विवेकानन्दाय तस्य जयन्त्यवसरे राष्ट्रिय युव दिवसावसरे श्रद्धाञ्जलिं समर्पितवन्तौ। राष्ट्रपतिना द्रौपदी मुर्मु इत्यनया प्रोदीरितं यत् स्वामी विवेकानन्दः एकः उत्कृष्टः आध्यात्मिक नेता आसीत्, यः भारतीयेभ्यः तेषां सुदृढ सांस्कृतिक न्यासं प्रति परिचयं प्रदत्तवान् आसीत्। असौ युवानः राष्ट्रनिर्माणाय मानवीय सेवायै पश्चिमीय देशान् यावत् भारतीय दर्शनस्य प्रसाराय च प्रेरिताः कृतवान् आसीत्। प्रधानमन्त्री नरेन्द्र मोदी अपि राष्ट्रिय युव दिवसावसरे भारतीय अध्यात्मं प्रतिस्थापकाय स्वामी विवेकानन्दाय प्रणमाञ्जलिं समर्पितवान्। प्रावोचत् यत् ऊर्जा उत्साहाभ्यां संवलितस्य स्वामिनः विवेकानन्दस्य विचाराः शुभ सन्देशाश्च युवानः सर्वदा प्रेरयन्ति। क्रीडा युव विषयक मन्त्रिणा अनुराग सिंह ठाकुरेणापि स्वामी विवेकानन्दाय श्रद्धाकुसुमानि समर्पितानि। निगदितवान् यत् स्वामी विवेकानन्दस्य लक्ष्यं साधयितुं पूर्णसमर्पणभावेन सह युवानः प्रेरितवान्। रक्षानुसन्धान विकास संघटनेन अद्य आकाशीय प्रक्षेपास्त्रस्य साफल्येन परीक्षणं कृतम्। परीक्षणस्य अवधौ ओडिशायाः चान्दीपुर तटे एकीकृत परीक्षण परिसरात् अल्पलम्बमाने मानवरहित लक्ष्यं साधितम्। अनया प्रक्षेपास्त्र प्रणाल्या निर्दिष्टं लक्ष्यं सफलतया प्रेषितं, तदनन्तरं नष्टीकृतम्। नवीनम् एतत् आकाशीय प्रक्षेपास्त्रम् आधुनिकरीत्या सुसज्जितं वर्तते, यत् तीव्रगत्या आक्रमण कर्तुं सक्षमो वर्तते। प्रक्षेपास्त्रस्य सफल परीक्षणेन अस्य सर्वाणि उद्देशानि सम्पूरितानि कृतानि। अत्रावसरे राजनाथ सिंहः अस्मै सफल परीक्षणाय रक्षानुसन्धान विकास संघटनाय, भारतीय वायुसेनायै, सार्वजनिक क्षेत्रस्य उपक्रमेभ्यः, रक्षोद्योगाय च वर्धापनानि प्रदत्तवान्। असौ कथितवान् यत् अस्याः प्रणाल्याः प्रोन्नतीकरणं देशस्य वायुरक्षा क्षमताम् इतोपि संवर्धयिष्यति।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अशेष उत्तरभारते भीषण शीतलहर्याः प्रकोपो वर्तते। ऋतुविभागेन राजस्थान, पञ्जाब, हरियाणा प्रदेशेषु अद्यापि शीतलहर्याः प्रवर्तमानस्य अनुमानो अभिव्यक्तः। एतदतिरिच्य उत्तरप्रदेश, हिमाचलप्रदेश, उत्तराखण्ड, बिहार, पश्चिम बंगाल, सिक्किम, मध्यप्रदेशे, असम, मेघालय, मिजोरम, त्रिपुरा राज्येषु च आगामि 3 दिवसात्मकं यावत् भीषण कुञ्झटिकायाः अनुमानः प्रकटितः। एतस्मात् कारणात् यातायातमपि प्रभावितं भविष्यति। ऋतुविभागेन प्रतिपादितं यत् इंदिरा गांधी अन्ताराष्ट्रिय विमानपत्तनके दृश्यता शून्यं वर्तते। 23 रेलयानानि अपि विलम्बेन प्रचलन्ति। संयुक्त राष्ट्र परिषदा एकस्मिन् प्रसारिते वार्तापत्रे मुम्बई आतंकी आक्रमणस्य प्रमुखस्य षड्यन्त्रकर्तुः आतंकी संघटनस्य लश्करे तैयबा इत्येतस्य समूहस्य सदस्यस्य हाफिज अब्दुल सलामी भुट्टावी इत्यस्य मृत्युः पुष्टि कृतः। संक्षिप्त वार्तापत्रे तस्मिन् लिखितं यत् आतंकवादिनः हाफिज सईदस्य सहयोगिनः भुट्टाव्याः मृत्युः पाकिस्तानस्य पंजाब क्षेत्रस्य मुरीदके क्षेत्रे पाकिस्तान प्रशासनस्य कारावासे हृदयाघातेन जातः। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय महाराष्ट्र यात्रावधौ 40,817,17,000,000 रूप्यकाणां परियोजनानां शुभारम्भं कृतवान्। तत्रावसौ श्रीमोदी अटल बिहारी वाजपेयी शेवरी न्हावा शेवा अटल सेतु इत्यस्य उद्घाटनम् अपि कृतवान्। स्वीय महाराष्ट्रस्य एकदिवसीय यात्रावधौ असौ नवी मुम्बय्यां भूरिशः विकासात्मक परियोजनानां शुभारम्भो विधास्यति। एकां जनसभाम् अपि सम्बोधयिष्यति, यत्र एषः 700,000,000 कोटि रूप्यकाणां व्ययेन निर्मितानां विकासात्मक परियोजनानाम् उद्घाटनं, लोकार्पणं, शिलान्यासं च करिष्यति। अनया आधारभूत विकासात्मक परियोजनया ऑरेंज गेट मरीन ड्राइव इत्येतयोः मध्ये यात्रा सरला तीव्रा च भविष्यति। प्रधानमन्त्री सूर्या क्षेत्रीय पेयजल परियोजनायाः प्रथमं चरणं राष्ट्राय समर्पयिष्यति। अनया विकासात्मक परियोजनया महाराष्ट्र पालघर ठाणे मण्डलयोः पेयजलापूर्तिः भविष्यति, याभिः प्रायः 14 लक्षं यावत् जनाः लाभान्विताः भविष्यन्ति। विदेश मन्त्रिणा डॉक्टर एस जयशंकरेण अमेरिकीय विदेशमन्त्रिणा एंटनी ब्लिंकनेन च सामुद्रिक सुरक्षा संबद्ध समाह्वानेषु सुविस्तृत चर्चा विहिता। ह्यः उभौ नेतारौ दूरभाषीय संलापद्वारा लालसागर क्षेत्रस्य सुरक्षा समाह्वानानि चर्चितवन्तौ। यूक्रेन संघर्ष घटनाक्रमेषु अपि विचारविमर्शो सञ्जातः। डॉक्टर जयशंकरेण गजां समेत्य पश्चिम एशियायाः साम्प्रतिकी स्थितिः अपि प्रशंसिता। भारतीय तटरक्षकाणां जापान देशीय तटरक्षकाणां च संयुक्ताभ्यासः अद्य चेन्नई नगरे सुसम्पन्नः। 5 दिवसीय अभ्यासोऽयं जनवरी 8 दिनाङ्कं यावत् प्रचलिष्यति। तटरक्षक क्षेत्र प्रमुखेण महानिरीक्षकेण डॉनी माइकल वर्येण अभ्यासस्य निरीक्षणं विहितम्। इंडोनेशियायां जकार्तायां एशियाई ओलंपिक लक्ष्य साधक प्रतिस्पर्धायां पुरुषाणां 50 मीटर राइफल 3 पोजिशन इति प्रतिस्पर्धायाम् अखिल श्योरान् स्वर्णपदकं विजितवान्। ऐश्वर्य प्रताप सिंह तोमरेण रजतपदकं विजितवान्। अखिलेन निर्णायकद्वन्द्वे 64% अंकाः अधिगताः इति वार्ताः।